सहस्रशीर्षा बुरुकः सहस्राक्षः सहस्रपादः स भूमिद्वं सर्वतस्प्रत्यातो तिष्ठदशाङ्गुलम् बुरुक एवेदद्वं सर्वं यद्भूतम् यच भाव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति एतावान्यसमहिमातो ज्यायांशपुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदयितपुरुषः पादोऽस्येहाभवत् पुनः ततो विखं व्यक्रामस्सा शासनान् शने अभिदतो विराडजा यद विराजो अधिपुरुषः स जातो अतर्षतपश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वभूतः सम्प्रतं प्रगताज्यम् पशुंसांशक्रे वायव्यानारण्याद्राम्यांशजे तस्माद्यज्ञा सर्वभूतरिचः सामानि जगिरे छन्दाद्वंसि जगिरे तस्माद्दजायत तस्माद्दश्वा अजायन्त ये केशो भया ततः गावो हजगिरे तस्माद्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् बुरुकं जातमग्रतः